अथ श्रीरघुवर्यतीर्थस्तुतिः। रघुनाथकराब्जोत्थं मूलरामपदार्चकम् रघुवर्यमहं वन्दे देवार्चा भाग्यसिद्धये। पेन्गोण्डा नामके ग्रामे हनुमत्स्थापकं मुनिम् रघुवर्यमहं वन्दे प्राणार्चा भाग्यसिद्धये। भीमानदी ददौ मार्गं यस्मै रामयुतायतम् रघुवर्यमहं वन्दे भवोत्तारणसिद्धये। रघूत्तमगुरोस्तारस्योपदेशविधायकम् रघुवर्यमहं वन्दे सन्मन्त्रजपसिद्धये। सच्छास्त्रं पाठयन्तं श्रीरघूत्तममुनिं प्रति रघुवर्यमहं वन्दे सच्छास्त्रज्ञानसिद्धये। मन्त्राक्षतप्रदानेन सत्पुत्रप्रापकं गुरुं रघुवर्यमहं वन्दे सत्पुत्रप्राप्तिसिद्धये। रघूत्तममुने स्वप्न उपदेशप्रदायकम् रघुवर्यमहं वन्दे ह्यश्रुतज्ञानसिद्धये। रघूत्तममुनिद्वारा मठवैभववर्धकम् रघुवर्यमहं वन्दे सद्वैभवसुसिद्धये। गजगह्वरगं तुङ्गभद्रातीरनिवासिनम् रघुवर्यमहं वन्दे नदीस्नानसुसिद्धये। पद्मनाभकवीन्द्रादिपूर्वे संस्थितमादरात् रघुवर्यमहं वन्दे गुर्वनुग्रहसिद्धये। सत्यात्मरचितं पद्यदशकं यः पठेत् सुधीः तस्यैताः सिद्धयः सर्वाः हस्तगानात्र संशयः। इति श्रीसत्यात्मतीर्थविरचिता श्रीरघुवर्यतीर्थस्तुतिः।